सरस्वती स्वरूपिणीं श्री महालक्ष्मी देव्यै नमः। इति स्नानं समर्पयामि। वस्त्र अभिवस्त्राणां सुता पूयमानः अभिचन्द्रा भट्टवेणोमिनं पुष्पा नदिना देवयोगः अम्बरं च विभो सम्पन्नरेखाचलं वस्त्रमेतं मया दत्तं मया परिवश्यताम्। वस्त्रं समर्पयामि। यज्ञापवीतं अक्षतलेन यज्ञापवीतं सर्वं पवित्र अక్కడే పూల అక్షతలే ఉన్న కలశాలు అక్కడ यज्ञापवीतार्थे अक्षतां समर्पयामि। परिमलगन्धं पूतोडिगन्धं गन्धद्वारान्तरादर्श नित्यपुष्टां करीषणे ईश्वरीयं सर्वभूतानां स्वामी अपर्पये श्रिया दिव्यश्रीप्रगन्धं समर्पयामि। पुष्पकुङ्कुमेण्याय देवनाय दूर्वापुष्पणे तद्रासुन्दरीकाण्डमस्वामे अनित्रासुन्दरीं समर्पयामि। पुष्पैः पूजयामि। अङ्गनायिनी रामणे पूजयामि। काल्यै नमः। गुरुं पूजयामि। सर्वरसपत्निवर्क्षिताय नमः। कटिं पूजयामि। जन्महीनाय नमः। जगनं पूजयामि। गम्भीरनाभये नमः। नाभिं पूजयामि। हरिपूज्याय नमः। उदरं पूजयामि। कौमार्यै नमः। हृदयं पूजयामि। मदनलोकमात्रे नमः। तनौ पूजयामि। अभयप्रदायिन्यै नमः। पुस्तकस्थ अभयप्रदायिन्यै नमः। सिंहवाहनाय नमः। मुखं पूजयामि। शिवायै नमः। ललाटं पूजयामि। अम्बिकायै नमः। शिरः पूजयामि। महादेव्यै नमः। सर्वाणि अंगानि पूजयामि। महाकाली महालक्ष्मी सरस्वती स्वरूपिणीं श्री महालक्ष्मी देव्यै नमः। इति अंगपूजां समर्पयामि। अथ अष्टोत्तरो अभी प्लेट गणेश ఉండాలి పట్టాలనైతే